கணேச அஷ்டகம் பிள்ளையாரை பற்றின எட்டு பத்திகளை கொண்ட இந்த அஷ்டக ஸ்தோத்திரம் பெரும்பாலும் பலருக்கு தெரியாத ஒரு புதிய ஸ்லோகம் அதனால் அதை இந்த விநாயக சதுர்த்தி நன்னாளில் பதிவு செய்கிறோம் நம்முடைய ஸ்லோக சாகரா நண்பர்கள் அனைவரும் இதை பாராயணம் செய்து பிள்ளையாரை வணங்கி பலன் பெற வேண்டும் यतो नन्दचक्तेरनन्दास्य जीवा प्रमेया निर्गुणादप्रमेया यदो यदोपाधि सर्वं धृदािन्नं सदादं गणेशं नमामो भजामः यदशा विरासी जगत् सर्वमेदत्तदाब्जा सनो विश्व को विश्वगुप्ता तदेन्द्रादयो मनुष्य सदादं गणेशं नमामो भजाम यदो वह्निभापूजलं स यदः सा हराश्चन्द्रमाव्योमवायु यदस्तावराजङ्गमावृक्षसङ्गणेशं न मामो भजाम यदो दानवागिनरायक्षसङ्ग यदश्चारणावारणा स्वापदा च यदः पक्षिकीडा यदो यदो यदोपुत्रिरज्ञ ननासो मुमुक्षो यदसम्बधो भक्तसन्दोषदास्युः यदो विघ्ननासो यद कार्यसिद्धि सदादं गणेशं नमामो मामो यदपुत्रसम्पद्यदो वाञ्जिधातो यदो भक्तविघ्नास्तानेकरूपा यदसोगमो काम एव सदादं गणेशं नमामो भजाम यदो नन्दशक्तिशेषो भवतरादारणेघ रूपे च सत् यतो ने गदा नाना सदा दं गणेशं न यदो भजाम यतो वेदवासो मनोभि सदा दिने दीदियत्ता दी दी गृह्णन्ती परब्रह्मरूपम् गणेशं श्रीगणेश उवाच पुनरुषे गणाधीश स्तोत्रमेतत्पडे नरः त्रिशन्ध्यं त्रिदिनं तस्य सर्वकार्यं भविष्यति योजभेदष्टदिवसं श्लोकाष्टकमिदं शुभं अष्टवारं च द्वितीयं तु सोष्ठधिरवाप्नुयाद् यः पडेन्मा समात्रं तु दशवारं दिने दिने समोचयेत् बन्धगतं राजवद्यं न संशयः विद्या कामो लभे विद्यां पुत्रार्धिपुत्रमाप्नुयाद् वाञ्छितां लभदेव सर्वा नेगविंशतिवारतः योज बेत पर या भक्त्य गजानन परो नर एव मुक्त्वा ददो देव गद प्रभु इति श्री गणेश पुराणे उपासना गंडे श्री गणेश संपूर्णम्